सारपरमाम् आद्याञ्जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। Number 6498. 6498. Achi. अचिष्णुधातु भ्रुवाम् इत्यतः अचीत्यनुवर्तते। उपधायाः अंगस्य इत्ययं वचनव्यत्ययेन अंगानाम् इति भवेत्। गमहन जनखन घसाम् इत्येतत् अंगस्य इत्यस्य विशेषणत्वेन वर्तते। तस्माद् अंगस्य इति वचनव्यत्ययेन अंगानाम् इति बहुवचनं भवेत्। अंगानाम् एतावत् पर्याप्तमिति मन्ये। गमहन जनखन घसाम् अंगानाम् उपधायाः लोपः अचि कृङिति अनङि। अत्र अंगानाम् इति वर्तते। यदि गमादयः अंगाः भवेयुः तर्हि तेभ्यः परः प्रत्ययः एव स्यात्। प्रत्यये सत्येव अंगसंज्ञा स्यात्। तस्मात् अत्र प्रत्यये परे इति अध्याहारः करणीयः। यद्यपि प्रत्यये इति न अनुवर्तते तथापि प्रत्यये परे इति प्रत्ययशब्दः अध्याहर्तव्यः। घसाम् अंगानाम् उपधायाः लोपः कदा भवति? प्रत्यये परे। कस्मिन् प्रत्यये परे? अचि नाम अजादौ प्रत्यये परे इति एकं विशेषणम्। अपरं विशेषणं कृङिति इति। प्रत्यये इत्यस्य विशेषणद्वयं वर्तते। अचि कृङिति इति। अजादौ अचि इत्यत्र तदादिविधिः। अजादौ प्रत्यये कृङिति प्रत्यये इति। अजादौ कृङिति प्रत्यये परे। अत्र अनङि इत्यस्ति। अनङि इति अनङि इति अत्र स्यात्। अनङि
अजादौ कृङिति प्रत्यये परे। गम इति गम धातुः गमलगतौ धातुः। हन इत्यपि हनहिंसागत्योः इति धातुः। जन इति धातुः जनी प्रादुर्भावे इति। खन खन नाम विदारणार्थकः कश्चन धातुर्वर्तते। एते चत्वारः धातवः। घस् घस् इति धातुपाठे कश्चन धातुर्नास्ति, किन्तु अद धातोः कदाचित् घस्ल आदेशो भवति। अद धातोः घस्ल आदेशः भवति। अयम् अद धातोः स्थाने आदिश्यमानः घस्। आदेशाद् ऊर्ध्वं तु घस्लपि धातुसंज्ञां प्राप्नोति। स्थानिवदादेशो नल्विधौ इति घस् अपि यस्मात् घस् अद इत्यस्य स्थाने आदिश्यते तस्मात् आदेशाद् ऊर्ध्वं धातुसंज्ञा लभते। एतेषाम् अङ्गानाम् उपधायाः लोपः स्यात्। कदा स्यात्? अजादौ किङिति प्रत्यये परे। प्रत्ययः अजादिः स्यात्, प्रत्ययः कित्वा ङित्वा स्यात्। किन्तु तेषु प्रत्ययेषु एकः प्रत्ययः वर्जनीयः। सः प्रत्ययः अङ् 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 इति प्रत्ययं वर्जयित्वा तदेव अत्र अनङि इत्युक्तं वर्तते। अनङि नाम न अङ् अनङ्, तस्मिन् अनङि इति। अङ् प्रत्ययं विहाय अन्येषु अजादिषु कित्सु ङित्सु वा प्रत्ययेषु परतः एतेषाम् उपधायाः लोपः स्यात्। आङ्ग्लभाषा एव प्रयुज्यते, मया एवं चिन्त्यते, अन्येन प्रायः न अवगच्छेयुरिति। गम हन जन खन घसां लोपः कङित्यनङि। गम हन जन खन घसां लोपः कङित्यनङि। येषाम् उपधायाः लोपः अजादौ कङिति न त्वङि। येषाम् उपधायाः लोपः, येषां प्रत्ययानां येषाम् अङ्गानां न प्रत्ययानाम् अङ्गानाम् उपधायाः लोपो भवेत्। कदा? अजादौ किङिति। अजादौ किङिति प्रत्यये परे, न तु अङि। अङि परे न भवति। अधुना गम धातो लिडः स्थाने तिप् आदेशः, तिपः स्थाने नल्। गम नल्, नल् इत्यस्य अ, नल् इत्यत्र लकारः इत्, नकारश्च इत्, तस्मात् अकारः एव अवशिष्यते।
अयं प्रत्ययः पित् पित्वात् ङित्वं नास्ति ङित्वाभावहेतोः गमः न जन इति अत्र न भवेत् तस्मात् आदौ किं भवेत् द्वित्वं भवेत् लिटि धातोरनभ्यासस्य इति गम् गम् अत्र हलादिशेषः कुहोश्चुः इति गकारस्य जकारादेशः स्यात् ज ग गम् इति अत्र इति नित् प्रत्ययः अत उपधायाः इति सूत्रं वर्तते अचोञिति इत्यत्र न भवेत् अत्र अस्य धातोः अन्ते मकारः हल् वर्तते अच् नास्ति तस्मात् अचोञिति इति वृद्धिर्न भवेत् किन्तु अत उपधायाः इति वृद्धिः अत उपधायाः जगाम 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 अतुस् इति प्रत्ययः ङित् तत्र पित्वं नास्ति ङित्वं वर्तते अपित् इति ङित् प्रत्ययः अत्र ङित्वात् ङित्वं न अत्र कित् इति कित् स्यात् कित्वम् अत्र ङित्वं नास्ति सार्वधातुकम् अत्र सार्वधातुकम् अपित् इति ङित्वं स्यात् अत्र लिट् सार्वधातुकं न भवति सार्वधातुकत्व अभावात् अत्र सार्वधातुकमपित् इति ङित्वं नास्ति असंयोगा लिट् कित् इति कित् स्यात् कित्वहेतोः गमः न जनखन घसां कङित्यनङि इति उपधालोपः प्राप्तः किन्तु प्रथमतः उपधालोपः भवेद्वा द्वित्वं भवेद्वा द्विर्वचनेचि अत्र आदेशः यः आदेशः भवेत् सः अचः स्थाने भवेत् निमित्तम् अपि अच् एव वर्तते तस्मात् अच् निमित्तः अजादेशः न भवेत् द्विर्वचने कर्तव्ये द्वित्वनिमित्ते अचि परे अचः आदेशः न स्यात् द्वित्वे कर्तव्ये इति द्विर्वचनेचि तस्मात् प्रथमतः द्वित्वं भवेत् गम गम जगम प्लस अतुस् गम अतुस् अधुना गमः न जनखना घसाम् इति उपधालोपो भवति इत्युपधालोपः स्यात् जग्म अतुस् जग्मतुः इति भवेत् जगाम जग्मतुः बहुवचनं जग्मुः तत्रापि उपधालोपो भवेत् तत्रापि अजादिः प्रत्ययो वर्तते अजादिकित् प्रत्ययः उस् तस्मात् तत्रापि उपधालोपो भवेत् तस्मात् जगाम जग्मतुः जग्मुः इति इड् भवेद्वा न वा
इति विचार्यम्। तत्र सूत्रं किं भवेत्? तत्र गम धातुः अनुदात्तो वा एका च उपदेशे अनुदात्तादिति सूत्रम् अत्र प्रवर्तते वा न वा? गम धातुः अनुदात्तोपदेशः खलु। गम इति पूर्वं किं लिखितम् अस्माभिः? एकाच् तु अस्ति, एकाच् भवत्येव। अनुदात्तः उदात्तेत्, तस्मात् धातुः अनुदात्तः। अनुदात्तः धातुः एकाचपि अनुदात्तत्वात् एकाच उपदेशे अनुदात्तः इति इट् न स्यात्। वलादावार्धधातुके परे अस्य इट् न स्यात्। किन्तु लिटि अन्यत् सूत्रं वर्तते। कृ सृ भृ वृ स्तु दृ सृ श्रुवो लिटि इति क्रादिनियमः वर्तते। क्रादिनियमम् अनुसृत्य अस्य धातोः इट् भवेद्वा न वा? भवेत्। क्रादिषु नास्ति, क्रादिषु नास्ति, तस्माद् इट् भवेत्। तो क्रादिनियमात् लिटि इट् भवेत्। भारद्वाजनियमं, भारद्वाजनियमेन किं भवेत्? भारद्वाजनियमात् इट् विकल्पेन भवेत्। तत्र अचस्तास्वत्थल्यनिटो नित्यम् इत्यत्र न भवेत्। अजन्तत्वं नास्ति। किन्तु उपदेशे अत्वतः, उपदेशे अकारवान् धातुरयम्, तस्मात् पाणिन्यनुसारेण पाणिनिमतेन इट् न भवेत्, थलि इट् न भवेत्। तासौ अस्य नित्यम् अनित्वात् थलि इट् न भवेत्। किन्तु नियमम् अनुसृत्य अस्य इट् भवेत्। ऋतो भारद्वाजस्य पाणिनिमतेन इट् न भवेत्, भारद्वाजमतेन इट् भवेत्। तस्मात् इट् विकल्पेन भवेत्। तस्मात् प्रथमतः सेट् पक्षः द्रष्टव्यः। गम प्लस थल, गम इथ इट् आगमः भवति। अधुना किं भवेत्? प्रथमतः द्वित्वं भवेत् विर्वचने चीति। अत्र अयम् अधुना अजादिः प्रत्ययः, तस्मात् द्वित्वनिमित्तः अजादिर्भवति। द्वित्वनिमित्तस्य अजादित्वात् उपधालोपः वा गुणो वा वृद्धिर्वा द्वित्वात् परमेव भवेत्। तस्मात् जगम इथ। अधुना किं भवेत्? न, तत्र पित्वं वर्तते खलु। असंयोगा लिट् कित् इति अत्र कित्वं नास्ति। थल् इत्यस्य पित्वात्, सिप् इत्यस्य पितः स्थाने थल् इति आदिश्यते। तस्मात् स्थानिवदादेशः अनल्विधौ इति थल् इत्यस्य पित्वं वर्तते, तस्मात् कित्वं नास्ति। तस्मात् अत्र गमः न जन इति उपधालोपः न भवेत्, जगमिथ इति स्यात्। जगमिथ। इड् अभावपक्षे किं भवेत्? गम थ, ज गम थ, ज गम थ। तत् किञ्चित् विचार्यमत्र। अधुना मकारस्य स्थाने किं भवेत्?
अयम् अपदान्तमकारः, न तु पदान्तमकारः, अपदान्तः मकारः। तस्य स्थाने अनुस्वारः भवेत्। नश्चापदान्तस्य झलि, झल् वर्तते, थकारः झल् वर्तते, नश्चापदान्तस्य झलि इति झलि इति अत्र अनुस्वारो भवेत्। जगम थ अनुस्वारो भवेत्। इतः परं किं भवेत्? अनुस्वारस्य किं भवेत्? अनुस्वारस्य ययि परसवर्णः, नकारः, थकारस्य सवर्णः, अनुनासिकः सवर्णः भवेत्। यस्माद् अनुस्वारः, अनुस्वारस्य स्थानं नासिका वर्तते, तस्मात् स्थाने अन्तरतमः थकारस्य स्थाने अन्तरतमः थकारस्य सवर्णः किं भवेत्? नकारः भवेत्। जगन्थ इति भवेत्। अत्र परसवर्णस्य विकल्पः नास्ति। अत्र विकल्पः नास्ति। विकल्पः कुत्र भवेत्? पदान्ते विकल्पो भवेत्, वा पदान्तस्य इति। अन्यत्र यदा अस्माभिः परसवर्णः क्रियते तत्र वा पदान्तस्य इत्येव प्रायः क्रियते विकल्पेन। अत्र पदान्तत्वाभावात् विकल्पः नास्ति। अनुस्वारस्य ययि परसवर्णः इति परसवर्णः भवेदेव। जगन्थ। जग्मथुः इति भवेत् द्विवचनं। जग्मथुः, जग्म तत्तु सरलम्। उत्तमपुरुषस्य एकवचनं नलुत्तमो इति स्यात्। तत्र नित्वाभावे वृद्धिर्न भवेत्। अत उपधायाः इति वृद्धिर्न भवेत्। जगम इति स्यात्। नित्वसत्त्वे जगाम इत्येव स्यात्। जगाम, जगम इति रूपद्वयं। द्विवचने बहुवचने च तत्र इडागमो भवेत्। क्रादिनियमात् इडागमो भवेत्। उपधालोपोपि भवेत्। तत्र इडागमे सति तस्य अष्ट्वं स्यात्, अजादित्वं स्यात्, प्रत्ययस्य अजादित्वं स्यात्। यदि प्रत्ययः अजादिः स्यात् तस्य कित्वम् अपि भवेत्। अजादिः कित् प्रत्ययः। गम व अत्र इडागमो भवेत्। इडागमे सति प्रत्ययस्य अजादित्वं वर्तते। यदि प्रत्ययः अजादिः तर्हि गमः न जन इति उपधालोपो भवेत्। तस्मात् जग्मिव इति भवेत्। जग्मिव, जग्मिम। जगाम, जग्मतुः, जग्मुः। जगमिथ, जगन्थ, जग्मथुः, जग्म। जगाम, जगम, जग्मिव, जग्मिम इति रूपाणि भवेयुः। लोटी लोटी इडागमः न स्यात्। आर्धधातुक अत्र अस्य धातोः अनित्वात् एका च उपदेशे अनुदात्तादिति इडागमः निषिध्यते। तस्मात् गम तास् इत्यस्ति। तत्रापि मकारस्य स्थाने अनुस्वारः स्यात्।
करणी तास् डा इत्यस्ति सर्वं न लिख्यते मया भवन्तः सर्वेपि जानन्ति अत्र टिलोपो भवेत् तस्मात् ता इति भवेत् तत्तु न द्रष्टव्यम् अधुना किन्तु अत्र किं भवेत् अत्र तासि परे तासः इट् न भवेत् एका च उपदेशे अनुदात्तादिति तस्मात् गम ता इत्येव स्यात् अधुना मकारस्य अनुस्वारः भवेत् अनुस्वारस्य परसवर्णो भवेत् नश्चापदान्तस्य झलि अनुस्वारस्य ययि परसवर्णः इति गन्ता इति रूपम् अयमेव अत्र विशेषः अन्यत् किञ्चित् अन्यः कश्चन विशेषः नास्ति सर्वं पूर्ववदेव गन्ता गन्तारौ गन्तारः गन्तासि गन्तास्थः गन्तास्थः गन्तास्मि गन्तास्वः गन्तास्मः इति रूपाणि स्युः क्षितं वर्तते गमेरिट् परस्मैपदेषु इति सूत्रम् गमेः पंचमी एकवचनम् इट् परस्मैपदेषु Hmm? 58 से इट् अस्त्येव वलादेः न आवश्यकं से इत्यस्ति तस्मात् वलादेः इति न अपेक्षितः अंगस्य अंगस्य इत्ययं विभक्ति विपरिणामात् अंगादिति भवेत् अंगादिति भवेत् से इत्यपि षष्ठी विभक्तौ विपरिणमेत् सकारस्य सस्य इति भवेत् गमेः अंगस्य अंगात् परस्य से इत्ययं सस्य इति षष्ठ्यन्ततया विपरिणमेत् सस्य सस्य नाम सस्य इत्ययम् आर्धधातुकस्य इत्यस्य विशेषणं भवेत् तस्मात् विशेषणं भवति चेत् तदादिविधिर्भवेत् अत्र सस्य नाम सकारादेः आर्धधातुकस्य सकारादेः आर्धधातुकस्य इट् स्यात् इट् आगमः स्यात् परस्मैपदेषु गमेः अंगात् परस्य सकारादेः आर्धधातुकस्य इट् स्यात् परस्मैपदेषु यदि सकारादिः आर्धधातुः तस्मात् परं यदि परस्मैपदं स्यात् तदा अस्य इडागमः स्यात् सकारादिरार्धधातुकः एव परस्मैपदं सकारादिरार्धधातुकम् एव परस्मैपदं स्यादिति न तस्मात् परः
परम परस्मैपदं स्यात्। परस्मैपदेषु गमेः परस्य सादेरार्धधातुकस्य इट् स्यात्। परस्मैपदेषु गमेः परस्य सादेः आर्धधातुकस्य सकारादेरार्धधातुकस्य अवयवः इडागमः स्यात्। परस्मैपदेषु परेषु लृटः तिप् शतासील् लृटोः इति गम् स्यति। अत्र स्य इति सकारादिरार्धधातुकः सकारादि आर्धधातुकं तस्मात् परं परस्मैपदं वर्तते। तस्मात् गमेरिट् परस्मैपदेषु इति। अत्र आर्धधातुकस्येड्वलादेः इति इट् नास्ति। आर्धधातुकस्येड्वलादेः इति किमर्थम् इट् न भवेत्? आर्धधातुकस्येड्वलादेः इत्येव इट् भवेद् वा? न भवेत्। किमर्थं न भवेत्? गम् धातुः अनुदात्तः। एका च उपदेशे अनुदात्तादिति आर्धधातुकस्येड्वलादेः इति इट् बाध्यते। आर्धधातुकस्येड्वलादेः इति आदौ प्राप्तम्। आर्धधातुकस्येड्वलादेः इति प्राप्तम्। अयं प्राप्तः इट् एका च उपदेशे अनुदात्तादित्यनेन बाध्यते। प्राप्तस्य बाधः भवति। तस्मात् आर्धधातुकस्येड्वलादेः इत्यनेन सूत्रेण इट् न भवेत्। तस्मात् अत्र इडर्थम् इट् प्राप्त्यर्थम् अन्यत् सूत्रम् अपेक्षितं। तदेव गमीरिट् परस्मैपदेषु इति। षत्वं स्यात् मूर्धन्यादेशः आदेशप्रत्ययोः इति गमिष्यति। So ardhadhatukasyeadvaladehe doesn't work here because it is negated by ekacha upadeshe anudatta. So this is a exception of this ardhadhatukasyeadvaladehe ityasya apavadaha एकाच उपदेशे अनुदात्तादिति तस्याप्यपवादः अयं गमीरिट् परस्मैपदेषु इति। अपवादस्य अपवादः। अयमेव क्वचित् प्रतिप्रसवः इति कथ्यते व्याकरणे। प्रतिप्रसवः नाम आदौ नष्टस्य पुनर्जननं प्रतिप्रसवः। सकृत् इड् गतम् इट् नास्ति इत्युक्तं, किन्तु पुनरपि अत्र इट् इत्यस्य प्रतिप्रसवः क्रियते।
गमिष्यति, गमिष्यतः, गमिष्यन्ति, गमिष्यसि, गमिष्यथः, गमिष्यथ, गमिष्यामि, गमिष्यावः, गमिष्यामः इति। लोट् लकारः तत्रापि इषुगमियमां छः इति भवेत्। शप् शप् इति शित्, शिति प्रत्यये परे इषुगमियमां छः इति छत्वं भवेत्। लड्वदेव गच्छतु गच्छतात्, तुह्योस्तातं आशिषि, लोड् आशिषि प्रयुज्यते चेत् तातं आदेशः विकल्पेन स्यात्। ततः गच्छतु गच्छतात्, गच्छतां गच्छन्तु, गच्छ गच्छ गच्छतात्, गच्छतं गच्छत, गच्छानि गच्छाव गच्छाम इति। लङ् अपि सरलम्। अगच्छत् इति स्यात्। अगच्छत्, अगच्छताम्, अगच्छन्, अगच्छः, अगच्छतम्, अगच्छत, अगच्छम्, अगच्छाव, अगच्छाम इति। अगच्छसि इति नास्ति खलु, तत्र इतश्च इति इकारस्य लोपो भवेत्। अगच्छः इति स्यात् मध्यमपुरुषे। विधिलिङ् गच्छेत् इति भवेत्। अतो येयः तत्सर्वं भवेत्। अतो येयः इत्यपि भवेत्। छ मकारस्य छ आदेशोऽपि भवेत्। इषुगमियमां छः इति, तत्र सार्वधातुकत्वात् शप् भवेत्। गच्छेत्, गच्छेत्, गच्छेतां, गच्छेयुः, गच्छेः, गच्छेतं, गच्छेत, गच्छेयं, गच्छेव, गच्छेम इति स्यात्। आशीर्लिङ् तत्र छ आदेशः न स्यात्, छादेशः न स्यात्। अन्यत् सर्वं तु अन्यत्र यथा अस्माभिः दृष्टं तथैव। यासुट् आगमः। गम्यात्, गम्यात्, गम्यास्तां, गम्यासुः, गम्याः, गम्यास्तं, गम्यास्त, गम्यासं, गम्यास्व, गम्यास्म इति स्यात्। अत्र लुङ्लकारार्थं किञ्चिदन्यत् सूत्रम् आवश्यकम्। पुषादि द्युतादि लदितः परस्मैपदेषु पुषादि द्युतादि लदितः परस्मैपदेषु नंबर 3155 अनुवृत्तिः छलेः लुङि अंग इत्यस्ति। प्रत्ययः परश्च धातोः
अत्र द्युतादि लृदितः इति प्रायः केषुचित् पुस्तकेषु स्यात्। लकारः ऋकारः एवं लिखितं स्यात्, किन्तु एवं लेखनीयम्। ल इति एवं न, अत्र एवं चेत् लकारः ऋकारश्च स्यात्। एवं चेत् ल इति स्वरः वर्तते खलु, अच्, लदितः इति, न तु लृदितः। तस्मादेव पूर्वस्मिन् पाठे मया किञ्चित् उक्तं खलु, लृ इत्ययम् अयं तु व्यञ्जनश्च स्वरश्च वर्तते, अच् च हल् च, किन्तु अयं स्वरः एव। अत्रापि लुदितः इति स्यात्, न तु लृदितः। तस्मादेव द्युतादि इति इकारः, तस्य किं भवेत्, इको यणचि इति यण् आदेशः भवेत् इकारस्य। यदि अयं स्वरः अच्, तदैव अत्र यणादेशो भवेत्। तस्मादेव पुस्तके किं वर्तते, द्युताद्युलदितः इति यकारः अस्ति, इकारः नास्ति तत्र, इकारस्य स्थाने यण् आदेशो भवेत्। मया तु स्पष्टतार्थम् एवं लिखितं, किन्तु पुषादि द्युताद्युलदितः इत्यस्ति, द्युताद्युलदितः। यदि संधिः क्रियते तर्हि यकारः स्यात्, इको यणचि इति। अयमपि अच् खलु। पुषादिः, अत्र पुषादिः नाम किम् इति अस्माभिः द्रष्टव्यं, धातुपाठे द्रष्टव्यं। पुषादिः, अत्र पुषधातुः कुत्र वर्तते, पुषधातु, तत्र अनुक्रमणिकायां पुषधातुः, पुषधातुम् अनुक्रमणि व्याख्याने किं लिखितं वर्तते, अत्र पश्यतु, षण्विकरणपुषादिः इति, षण्विकरणपुषादिः इति। षण्विकरणः कस्मिन् गणे भवति, षण्विकरणः दिवादिगणे भवेत्। दिवादिभ्यः षण् इति दिवादिगणस्य विकरणप्रत्ययः षण्। तस्मात् अस्माभिः दिवादिगणस्थः पुषधातुः स्वीकार्यः। अधुना दिवादिगणे गच्छतु। अथ पुषादयः इत्यस्ति, अथ पुषादयः प्राप्तं किम्, अथ पुषादयः, गॉट इट। पुषपुष्टौ इत्यस्ति, दिवादिगणस्थः पुषपुष्टौ इत आरभ्य पुषधातुः प्रवर्तते। पुषादिधातवः, पुषादिगणः, पुषादयः, पुष शुष तुष दुष श्लिष कुत्र अयं गणः समाप्यते इत्यस्माभिरवगन्तव्यं। कुत्र समाप्यते, पुषादिगणः कुत्र समाप्यते, आदिः तु पुष इति, राधादयो अनुदात्ता उदात्तेतः इत्यस्ति, किन्तु तत्रापि पुषधातुः न पुषादिः न समाप्तः। ततः परम् अपि पुषादिरेव, रथ नश एतत् सर्वं, शमु तमु दमु एतत् सर्वं पञ्चषष्टितमे पृष्ठे पश्यतु।
तत्र पंचषष्टितमे पृष्ठे पुषादयः दिवादयश्च वृत्ताः इत्यस्ति। पुषादयो वृत्ताः नाम समाप्ताः इति। यत्र कश्चन गणः यत्र वृत्तः वृत्त इति वा वृत्तः इति वा कथ्यते तत्र सः गणः समाप्तः इत्यवगन्तव्यम्। अत्रैव अस्ति खलु पुषादयो वृत्ताः इति। तस्मात् पुषादिगणः एतावत्पर्यन्तं भवति इत्यवगन्तुं पार्यते। पुषपुष्टौ इत्येतदारभ्य गृधु इति धातुपर्यन्तं पुषादयः। एते धातवः अत्र पुषादि इति सूत्रे निर्दिष्टाः। अधुना द्युतादयः के इति ज्ञातव्यम्। द्युतदीप्तौ इत्यस्ति। द्युतादि कुत्र? द्युत भादिगणे वर्तते। भादिगणे तत्र 84,400 तत्र द्युतदीप्तौ अथ द्युतादयः इत्यस्ति। अथ द्युतादयः तत्र द्युतदीप्तौ इति द्युतादीनाम् आरम्भः। कुत्र द्युतादिगणः कुत्र अवसीयते इति तत्र 32तमे पृष्ठे द्युतादयो वृतादयश्च वृत्ताः इत्यस्ति। एतावत्पर्यन्तं नाम कृपु सामर्थ्ये इति धातुपर्यन्तं द्युतादिगणः। एते सर्वेपि धातवः द्युतदीप्तौ इत्येतदारभ्य कृपु सामर्थ्ये इति पर्यन्तं ये धातवः पठिताः ते सर्वेपि अत्र द्युतादयः द्युतादि इति निर्दिष्टाः। पुषादयः द्युतादयः लुदितः ल इत् येषां ते लुदिताः। येषां धातूनां ल इत्संज्ञकः वर्तते ते सर्वेपि धातवः लुदिताः। लुदितः गमलगतौ इत्यस्ति। गमलगतौ इति लुदित धातुः। मुचलमोचने इत्यस्ति। मुचलमोचने गमलगतौ ल इत् वर्तते तस्मात् लुदित धातुः इति कथ्यते। गमलगतौ अपि लुदित धातुः। एतेषां धातू एतेषां धातूनां एतेभ्यः धातुभ्यः परस्य चिलेः स्थाने अङ् आदेशः भवेत्। परस्मैपदेषु परेषु
चलि इति तु लुङि एव भवति, तस्मात् लुङीति विशिष्य वक्तव्यं न भवेत्। पूर्वमस्माभिः च्लेः स्थाने सिच् इत्यस्य आदेशः च्लेः सिच् इति उत्सर्गतः भवति। तस्य अपवादोऽयं पुषादिद्युतादि लदितां धातूनां सिच् न भवति, अङ् भवेत्। च्लेः इत्यस्य अङ् आदेशो भवेत्। लदितः परस्मैपदेषु लदितः षण्विकरण पुषादेः द्युतादेः लदितश्च परस्य चलेरङ् परस्मैपदेषु षण्विकरणपुषादेः। अत्र षण्विकरण इति विशेषणं किमर्थम्? अन्येषां पुषधातूनां व्यावृत्त्यर्थम्। अन्ये पुषधातवः, कश्चन पुषधातुः शब्विकरणः वर्तते भ्वादिगणे, तेषां धातूनां व्यावृत्त्यर्थं, व्यावृत्तिः नाम एक्स्क्लूषन्, एक्स्क्लूषन्, व्यावृत्त्यर्थम् अत्र षण्विकरणः इति विशेषणं। षण्विकरणपुषादेः द्युतादेः, द्युतादीनां विशेषणं न अपेक्षितम्, एकः एव द्युतधातुर्वर्तते, तस्मात् तत्र विशेषणं न अपेक्षितं। यत्र व्यावृत्तिरपेक्षिता तत्रैव प्रायः विशेषणानां प्रयोगो वर्तते। जयश्रीः इति कथ्यते चेत् का जयश्री इति तत्र विशेषणं दातव्यं भवति। रामनाथन् इत्यस्य विशेषणं न अपेक्षितम्, एकः एव वर्तते अत्र। त्रिपुरसुन्दरी इत्यस्यापि विशेषणं न अपेक्षितम्। तस्मात् यत्र व्यावृत्तिः अपेक्षिता तत्रैव विशेषणम् अपेक्षितं भवति। तत्र कश्चन किञ्चित् वाक्यं मया स्मर्यते। संभवव्यभिचाराभ्यां स्यादर्थवद्विशेषणम् इति। यत्र विशेषणस्य संभवः अस्ति तत्रैव विशेषणं भवेत्। यत्र व्यभिचारः अपि स्यात् तत्रैव विशेषणं भवेत्। संभवव्यभिचाराभ्यां, यदि मया रक्तं वस्त्रम् इत्युच्यते तत्र वस्त्रे रक्तत्वस्य संभवः अस्ति। रक्तवर्णस्य वस्त्रे संभवः अस्ति, तदैव विशेषणं भवेत्। यदि वस्त्रे रक्तता एव न स्यात् तदा रक्तत्वेन वस्त्रः विशेष्टुम् अयोग्यः। तस्मात् संभवः अपेक्षितः। व्यभिचारः अपि स्यात्। यदि वस्त्रे सदैव वस्त्रे रक्तत्वं स्यात् तर्हि रक्तं वस्त्रम् इति वक्तव्यं न भवति, वस्त्रम् इत्येव पर्याप्तम्। वस्त्रः यदा रक्तत्वं व्यभिचरति नाम कदाचित् रक्तत्वं विहाय अन्यत्र गच्छेत् वस्त्रं। श्यामः वस्त्रः स्यात्, श्वेतो वस्त्रः स्यात्, रक्तत्वस्य संभवः अप्यस्ति, रक्तत्वस्य व्यभिचारोऽप्यस्ति।
तदा रक्तं वस्त्रम् इति वक्तव्यं भवेत्। किमर्थं वक्तव्यं भवति? अन्येषां व्यावर्तनार्थम्। अयं श्वेतः न कृष्णः न, कृष्णं न श्वेतं वस्त्रं न इति अन्येषां वस्त्राणां व्यावृत्त्यर्थं व्यावर्तनार्थं रक्तं वस्त्रम् इति वक्तव्यं भवति। न शीतेन न चोष्णेन वह्निः क्वापि विशेष्यते इत्यस्ति। वह्निः शीतः इति वक्तुं न शक्यते। शीतत्वं वह्नौ नास्ति। शीतत्वस्य संभवः एव वह्नौ नास्ति। उष्णः वह्निः इत्यपि न वक्तव्यं भवति। वह्निः उष्णः एव तत्र व्यभिचारः नास्ति। शीतत्वस्य वह्नौ संभवः नास्ति, उष्णत्वस्य वह्नौ व्यभिचारः नास्ति। तस्मात् संभवव्यभिचाराभ्यामेव विशेषणं भवति इति। अत्र षण्विकरणः इति षण्विकरणत्वस्य पुषादौ संभवः, पुषधातौ संभवः वर्तते। तस्य व्यभिचारः अपि स्यात्। कदा व्यभिचारः स्यात्? अन्ये पुषधातवः सन्ति, तत्र षण्विकरणः न भवेत्। तस्मादत्र व्यावर्तनार्थं विशेषणम् अपेक्षितं भवति। षण्विकरणपुषादेः द्युतादेः लुदितश्च परस्य चलेः अङ् परस्मैपदेषु। अधुना तु सर्वं स्पष्टं। गम् धातुः लुङ्लकारः, लुङः तिप् तक इकारस्य इतश्च इति लोपोऽपि भवेत्। गम् तकारः। अधुना चलेः चली लुङि गम् चली तकारः। अधुना चलेः सिच् इति उत्सर्गः, तस्य अपवादत्वेन पुषादि द्युतादि लुदितः परस्मैपदेषु। गम् धातोः लुदित्वात् पुषादि द्युतादि लुदितः परस्मैपदेषु इति अङ् आदेशो भवेत्। गम् अङ् इत्यत्र ङकारः इत् अकारः एव शिष्यते। गम् अत्। अधुना अङ् इत्ययम् आर्धधातुकः, ङित् आर्धधातुकः, अजादिश्च, अजादिः ङित् आर्धधातुकः। तदा गम् इत्यस्य अङ्गस्य किं भवेत्? गमः न जनख न घसां लोपः कङित्यनङि भवेद्वा? अम्। अत्र अस्य ङित्वं वर्तते। कङिति इति तु अस्ति एव। अजादित्वम् अप्यस्ति। आर्धधातुकत्वम् अप्यस्ति। कङिति अचि किङिति इत्यस्ति एव, न तु अङि अनङि इत्यस्ति खलु। तस्मात् अनङि इति अङ् इत्यस्य व्यावर्तनं वर्तते। अङ् वर्जम् अनङि इति सूत्रे अनङि इत्यंशः वर्तते। तस्मादत्र उपधायाः लोपः न भवेत्। यद्यपि अयं ङित् अजादिः तथापि उपधालोपो न भवेत्। तस्मात् अगमत् अट् लुङ् लङ् लृङ् ष्वडुदात्तः इति अट् अगमत्। अगमत् अगमताम् अगमन् इत्यादि। अगमः अगमतम् अगमत अगमम् अगमाव अगमाम। सरलम्।
लृङ् लकारे तो सरलमेव, तत्रापि गमेरिट् परस्मैपदेषु इति इडागमः स्यात्, अगमिष्यत् इति स्यात्। अगमिष्यत्, अगमिष्यताम्, अगमिष्यन्, अगमिष्यः, अगमिष्यतम्, अगमिष्यत, अगमिष्यम्, अगमिष्याव, अगमिष्याम इति लृङ् लकारस्य रूपाणि। अधुना भूधातो भादिगणस्य परस्मैपदिनः धातवः लघुकौमुद्यां समाप्ताः, न तु समाप्ताः किन्तु लघुकौमुद्यां समाप्ताः। अन्येपि परस्मैपदिनः धातवः वर्तन्ते, सर्वेपि अत्र न विचारिताः। केचन धातवः अत्र निर्दिष्टाः उदाहृतानां धातूनामेव समानाः वर्तन्ते, तेषां रूपाणि समानानि वर्तन्ते। अन्ये धातवः, ये केचन धातवः वर्तन्ते, ते सिद्धान्तकौमुद्यादिषु ग्रन्थेषु तेषां विशेषेण निर्देशः द्रष्टव्यः। अथ गम् धातोः आत्मनेपदिनः इतः परं द्रष्टव्याः भवन्ति, ततः परम् उभयपदिनः द्रष्टव्याः भवन्ति भादिगणस्य। नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तु कामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्।